श्रीगुरुभ्यो नमः। हरिः ओम्। Shri Varaha Sahasranama Stotram. Shri Shankar उवाच। यः पूजयेत् परमात्मानं श्रीमुष्णेशं महाप्रभुम् वराहस्य सहस्रेण नाम्नां पुष्पसहस्रकैः हतकण्टकसाम्राज्यं लभते नात्र संशय। श्रीपार्वती उवाच। किं तन्नाम सहस्रं मे येन साम्राज्यमाप्नुयात्। ब्रूहि शङ्कर तत्प्रीत्या वराहस्य महात्मनः। श्रुत्वा वराहमाहात्म्यं न तृप्ति जायते क्वचित्। को अनृतृप्तयेत्तनुब्रूद्गुणसारविधाम्बर। श्रीशङ्कर उवाच। शृणु देवी प्रवक्ष्यामि पवित्रं मङ्गलं परम्। धन्यं यशस्यमायुष्यं गोप्यात् गोप्यतरं महत्। इदं पुराणकस्यापि प्रोक्तं गोप्यं तवापि च। तथापि च प्रवक्ष्यामि मदङ्गार्धः शरीरिणि। सदाशिवा ऋषिशास्य वराहो देवता स्मृतः। छन्दो अनुष्टुप् विश्वनेता कीलकं च शराग्रब्रूत्। ह्रीं बीजम् अस्त्रं क्लीं कवचं श्रीं इहोच्यते। विश्वात्मा परमो मन्त्रो मन्त्रराजमुदीरयेत्। हुङ्कार हृदयेन्यस्य वराहयेति मूर्धनि। भूर्भुवस्वशिखायां च नेत्रयो भूपतिन्यसेत्। सर्वज्ञाय नमो अस्त्रं च श्रीं ह्रीं क्लीं हुं च भूमपि। हां हीं हूं हैं हौं हः इति स्वीयाङ्गुष्ठद्वयादिकः। एवं स्वाङ्गकृत्यासो मन्त्रमेतमुदीरयेत्। इज्यो योगप्रियो नेता यज्ञपृष्ठो वृकोदरः। सूत्रकृल्लोकसूत्रं च चतुर्मूर्तिश्चतुर्भुजः। विनियोगः। अस्य श्रीवराहसहस्रनामस्तोत्रमहामन्त्रस्य श्रीसदाशिवो ऋषिः, अनुष्टुप् छन्दः, श्रीवराहो देवता, विश्वनेता इति कीलकम्, ह्रीं बीजम्, क्लीं अस्त्रम्, श्रीं कवचम्, विश्वात्मने नम इति परमो मन्त्रः, हुङ्काराय नम इति हृदये, वराहाय नम इति मूर्धनि, भूर्भुवः सुव इति शिखे, भूपतये नम इति नेत्रयोः, सर्वज्ञाय नम इति अस्त्रम्। श्रीवराह प्रीत्यर्थे सहस्रनाम जपे विनियोगः। करन्यासः। हां अङ्गुष्ठाभ्यां नमः। हीं तर्जनीभ्यां नमः। हूं मध्यमाभ्यां नमः। हैं अनामिकाभ्यां नमः। हौं कनिष्ठिकाभ्यां नमः। हः करतलकरपृष्ठाभ्यां नमः। हृदयादिज्ञासः। हां हृदयाय नमः। हीं शिरसे स्वाहा। हूं शिखायै वषट्। हैं कवचाय हुं। हौं नेत्रत्रयाय वौषट्। हः अस्त्राय फट्। भूर्भुवः सुवरोम् इति दिग्बन्धः। ध्यानम्। नमः श्वेतवराहाय नमस्ते परमात्मने लक्ष्मीनाथाय नाथाय श्रीमुष्णब्रह्मणे नमः। युज्यो योगप्रियो नेता यज्ञपृष्ठो वृकोदरः। सूत्रकृल्लोकसूत्रं च चतुर्मूर्तिश्चतुर्भुजः। सहस्रनामस्तोत्रम्। श्रीवराहो भूवराह परञ्ज्योतिः परात्परः परमपुरुषः सिद्धः विभुव्योमचरो बली अद्वितीयः परं ब्रह्म सच्चिदानन्द विग्रहः निर्द्वन्द्वो निरहङ्कारो निर्मायो निश्चलो मलः विशिको विश्वरूपश्च विश्वदृग्विश्वभावनः विश्वात्मा विश्वनेता च विमलो वीर्यवर्धनः विश्वकर्मा विनोदी च विश्वेशो विश्वमङ्गलः विश्वो वसुन्धरानाथो वसुरेता विरोधहृत् हिरण्यगर्भो हर्यश्वो दैत्यारी हरसेवितः महातपा महादर्शो मनोज्ञो नैकसाधनः सर्वात्मा सर्वविख्यातः सर्वसाक्षी सतां पतिः सर्वगः सर्वभूतात्मा सर्वदोषविवर्जितः सर्वभूतहितो सङ्गः सत्यसत्यव्यवस्थितः सत्यकर्मा सत्यपतिः सर्वसत्यप्रियो मतः आदिव्यादिभ्यो हर्ता मृगान्गो नियमप्रियः बलवीरत्तपश्रेष्ठो गुणकर्ता गुणी बली अनन्तप्रथमो मन्त्रः सर्वभावविदव्ययः सहस्रनाम चानन्तो अनन्तरूपो रमेश्वरः अगातनिलयोपारो निराकारो निरायुधः अमोघदृक् अमेयात्मा वेदवेद्यो विषाम्पतिः विहृतिः भव्यो भवहीनो भवान्तकः भक्तप्रियः पवित्राङ्घ्रिसुनासः पवनार्चितः भजनीयः गुणो दृश्यो भद्रो भद्रयशा हरिः वेदान्तकृद्वेदवन्द्यो वेदाध्यायन तत्परः वेदगोप्ता धर्मगोप्ता वेदमार्गप्रवर्तकः वेदान्तवेद्यो वेदात्मा वेदातीतो जगत्प्रियः जनार्दनो जनाध्यक्षो जगदीशो जनेश्वरः सहस्रबाहु सत्यात्मा हेमाङ्गो हेमभूषणः हरिदाश्वप्रियो नित्यो हरिपूर्णो हलायुधः अम्बुजाक्षोऽम्बुजादारो निर्जरश्च निरङ्कुशः निष्ठुरो नित्यसन्तोषो नित्यानन्दपदप्रदः निर्जरेशो निरालम्बो निर्गुणोऽपि गुणान्वितः महामायो महावीर्यो महातेजः महोद्यतः मनो अभिमानी मायावी मानतो मानलक्षणः मन्दो मानी मनःकल्पो महाकल्पो महेश्वरः मायापतिमानपति मानसपति ईश्वरः अक्षोभ्यो बाह्य आनन्दी अनिर्देश्योपराजितः अजोऽनन्तो प्रमेयश्च सदानन्दो जनप्रियः अनन्तगुणगम्भीर उग्रकृत्परिवेष्टनः जितेन्द्रियो जितक्रोधो जितामित्रो जयो जयः सर्वारिष्टार्तिहा सर्वहृदन्तरनिवासकः अन्तरात्मा परात्मा च सर्वात्मा सर्वकारकः गुरुः कपिकिटीकान्तः खञ्जाक्षः खगवाहनः सुशर्मा वरदर्शार्ङ्गी सुदासाभीष्टदप्रभुः झिल्लिकातनयप्रेषी जिल्लिका मुक्तिदायकः गुणजित्खतितः कालक्रोडकोलश्रमापहः किटीकृपापरस्वामी सर्वदृक् सर्वगोचरः योगाचार्यो मतो वस्तु ब्रह्मण्यो वेदसत्तमः महालम्भोष्टकश्चैव महादेवो मनोरमः ऊर्ध्वबाहु इव स्थूलो श्येन सेनापतिः कनिः दीर्घायुः शङ्करकेशी सुतीर्थो मेघनिस्वनः अहोरात्रः सूक्तवाकः सुहृन्मान्यः सुवर्चलः सारभृत् सर्वसारश्च सर्वग्रह सदागतिः सूर्यचन्द्रकुजोऽज्ञश्च देवमन्त्रिभृगुषणिः राहुकेतुग्रहपति यज्ञभृद्यज्ञसाधनः। सहस्रपात् सहस्राक्षः सोमकान्तः सुधाकरः। यज्ञो यज्ञपतिज्ञाग्नि यज्ञाङ्गो यज्ञवाहनः। यज्ञान्तकृत्यज्ञगुह्यो यज्ञकृत्यज्ञसाधकः। इडागर्भस्रवत्कर्णो यज्ञकर्मफलप्रदः। घोपति श्रीपति घोणत्रिकालज्ञशुचिश्रवाः। शिव शिवतरः सूरः शिव श्रेष्ठः शिवार्चितः। शुद्धसत्त्वः सुरार्तिग्धक्षेत्रज्ञो अक्षरादिक्रोत्। शङ्की चक्री गदी खड्गी पद्मी चण्डपराक्रमः। छण्डकोलाहलशार्ङ्गी स्वयम्भू गृहभुग्विभुः। सदाचारः सदारम्भो दुराचारनिवर्तकः। ज्ञानी ज्ञानप्रियोपज्ञो ज्ञानदो ज्ञानदोयमी। लयोदकविहारी च सामगानप्रियो गतिः। यज्ञमूर्ति ब्रह्मचारी यज्वा यज्ञप्रियो हरिः। सूत्रकृल्लोकसूत्रश्च चतुर्मूर्ति चतुर्भुजः। त्रयीमय त्रिलोकेश त्रिधामा कौस्तुभोज्ज्वलः। श्रीवत्सलाञ्छन श्रीमान् श्रीधरो भूधरोर्भगः। वरुणो वारुणो वृक्षो वृषभो वर्धनो वरः। युगाधिकृत्युगावर्तः पक्षो मासो ऋतुयुगः। वत्सरो वत्सलो वेदः शिपिविष्टः सनातनः। इन्द्रत्राता भयत्राता क्षुद्रकृत् क्षुद्रनाशनः। महाहनु महाघोरो महादीप्ति महाव्रतः। महापादो महाकालो महाकायो महाबलः। गम्भीरघोषो गम्भीरो गभीरो घुर्घुरस्वनः। ओंकारगर्भोऽन्यग्रोधो वषत्कारो हुताशनः। भूयान् बहुमतो भूमा विश्वकर्मा विषाम्पतिः। व्यवसायो घर्मशश्च विदितो अभ्युत्थितो महः। बलविद्बलवान् दण्डी वक्रधंष्ट्रो वशो वशी। सिद्धसिद्धिप्रदः साध्यः सिद्धसङ्कल्प ऊर्जवान्। द्रुतारी असहायश्च सुमुखो बट्वामुखः। वसुर्वसुमना शरीरो वसुधाप्रदः। पीताम्बरी वासुदेवो वामनो ज्ञानपञ्जरः। नित्यतृप्तो निराधारो निस्सङ्गो निर्जितामरः। नित्यमुक्तो नित्यवन्द्यो मुक्तवन्द्यो मुरान्तकः। बन्धको मोचको रुद्रो युद्धसेना विमर्दनः। प्रसारणो निषेधात्मा भिक्षु भिक्षु प्रियो रुजुः। महाहंसो भिक्षुरूपी महागन्धो महाशनः। मनोजपः कालकालो कालमृत्युः सभाजितः। प्रसन्नो निर्विभावश्च भुविधारी दुरासदः। वसनो वासवो विश्ववासवो वासवप्रियः। सिद्धयोगी सिद्धकामः सिद्धिकामः शुभार्थवेत्। अजेयो विजयीन्द्रश्च विशेषज्ञो विभावसुः। ईक्षामात्रजगत्स्रष्टा भ्रूभङ्गनियताखिलः। महाद्वगोदिघीशेषो मुनिमान्यो मुनीश्वरः। महाकायो वज्रकायो वरदो वायुवाहनः। वदान्यो वज्रभेदी च मधुहृत्कलिदोषः। वागीश्वरो वाजसनो वानस्पत्यो मनोरमः। सुब्रह्मण्यो ब्रह्मदनो ब्रह्मण्यो ब्रह्मवर्धनः। विष्ठम्बी विश्वहस्तश्च विश्वाहो विश्वतोमुखः। अतुलो वसुवेघोऽर्कः सम्राटः साम्राज्यधायकः। शक्तिप्रियः शक्तिरूपो मारशक्तिविभञ्जनः। स्वतन्त्रः सर्वतन्त्रज्ञो मीमांसितगुणाकरः। अनिर्देश्य वपुश्रीशो नित्यश्रीनित्यमङ्गलः। नित्योत्सवो निजानन्दो नित्यभेदी निराश्रयः। अन्तश्चरो भवादीशो ब्रह्मयोगी कलाप्रियः। गोब्राह्मणहिताचारो जगदितः महाव्रतः। धुर्ध्येयश्च सदा ध्येयो धुर्वासादिविभोदनः। दुरापो धुर्धियां गोप्यो धूराद्धूरसमीपगः। वृषाकपिक्खपिक्खार्य कारणकारणक्रमः। ज्योतिषां मतन ज्योतिज्योतिश्चक्रप्रवर्तकः। प्रथमो मध्यतारः सुतीक्ष्णो तर्ककार्यवान्। सुरूपश्च सदा वेत्ता सुमुखः सुजनप्रियः। महाव्याकरणाचार्यः शिक्षाकल्पप्रवर्तकः। स्वच्छन्दोमयस्वेच्छा स्वहितार्ता विनाशनः। साहसी सर्वहन्ता च सम्मतो निन्दितो सक्रोत्। कामरूपः कामपालः सुतीर्त्योतक्षमाकरः। ज्वाली विशालश्च परो वेदकृज्जनवर्धनः। वेद्यो वैद्यो महावेदी वीरः विषमो महः। इति भानुग्रहश्चैव प्रग्रहो निग्रहोऽग्निः। उत्सर्गसन्निषेधश्च सुप्रतापप्रतापद्रोत्। सर्वायुधधरशाली सुरूपः सप्रमोदनः। चतुष्किष्कुः सप्तपादः सिंहस्कन्दत्रिमेकलः। सुधापानरतो रिग्नः सुरमेढ्यः सुलोचनः। तत्त्ववित्तत्त्वगोप्ता च परतत्त्वप्रजाकरः। ईशान ईश्वरोऽध्यक्षो महामेरु अमोघद्रोक्। भेदप्रभेदवादी च स्वाद्वैतः परिनिष्ठितः। वागहारी वंशकरो निमित्तस्थो निमित्तग्रोत्। नियन्ता नियमो यन्ता नन्दको नन्दिवर्धनः। षड्विंशको महाविष्णु ब्रह्मज्ञो ब्रह्मतत्परः। वेदकृत्नाम जानन्तत् नामा शब्दादिगकृपः। धम्भो धम्बकरो धम्ब वंशो वंशकरो वरः। अज निर्जनिकर्ता च सुराध्यक्षो युगान्तकः। धर्मरोमा बुधाध्यक्षो मानुकूलो मधुत्ततः। शन्तनुशङ्कर सूक्ष्म प्रत्यज चण्डशासनः। वृत्तनासो महाग्रीव शम्भुग्रीवो महानृणः। वेदव्यासो देवभूति अन्तरात्मा हृदालयः। महाभागो महास्पर्शो महामात्रो महामनाः। महोदरो महोष्कश्च महाजिह्वो महामुखः। पुष्करतुम्बुरुकेति स्थावरस्थितिमत्तरः। श्वासायुधः समर्थश्च वेदार्थः सुसमाहितः। वेदशीर्ष प्रकाशात्मा प्रमोदः सामघायनः। अन्तर्भाव्यो भावितात्मा महीदासो दिवस्पतिः। महासुदर्शनो विद्वान् उपहारप्रियोच्युतः। अनलोऽभिषको गुप्तः शोभनो निरपग्रहः। पाशाकरो महावर्ग सर्वदेश विभागकृत्। कालकण्ठो महाकेशो लोमेश कालपूजितः। आसेवनो अवसानात्मा बुद्ध्यात्मा रक्तलोचनः। नारङ्गो नरकोद्धर्ता क्षेत्रपालो दुरिष्टः। हुङ्कारगर्भो दिग्वासा ब्रह्मेन्द्राधिपतिबलः। वर्चस्वी ब्रह्मवदनक्षत्रबाहुविदूरगः। चतुर्थवा चतुष्पा च चतुर्वेदप्रवर्तकः। चातुर्होत्रकृतव्यक्तः सर्ववर्णविभागकृत्। महापतिगृहपति विद्याधीशो विषाम्पतिः। अक्षरो दोक्षजोदूर्तो रक्षिता राक्षसान्तक्रोत्। रजः सत्त्वतमोहन्ता कूटस्थप्रकृते परः। तीर्थकृत्तीर्थवासी च तीर्थरूपी ह्यपाम्पतिः। पुण्यबीजः पुराणर्षि पवित्रः परमोत्सवः। शुद्धिकृत् शुद्धितः शुद्ध शुद्ध सत्त्वनिरूपकः। सुप्रसन्नः शुभार्होतः शुभदित्सु शुभप्रियः। यज्ञभागभुजां मुख्यो यक्षगानप्रियो बली। समोतमोदो मोदात्मा मोद्गो मोक्षदस्मृतिः। परायण प्रसादश्च लोकबन्धु बृहस्पतिः। लीलावतारो जनन विहीनो जन्मनाशनः। महाभीमो महाकर्तो महेश्वासो महोदयः। अर्जुनो वासुरप्रख्यो विदोषो विष्टश्रवाः। सहस्रपात् सभाग्यश्च पुण्यपाको दुरव्ययः। कृत्यहीनो महावाग्मी महापापविनिग्रहः। तेजोपहारि बलवान् सर्वधारी विधूषकः। खविकण्टगतिकोष्ठो मणिमुक्ता जललुप्तः। अप्रमेयगति कृष्णो हंसश्चैव शुचिप्रियः। विजयीन्द्रः सुरेन्द्रश्च वागीन्द्रो वाक्पतिप्रभुः। स्थिरश्चीनगतिः शुक्लः सारग्रीवोदरादरः। प्रपातः सर्वतो भद्रो महाजन्तुमहौषधिः। प्राणेशो वर्धकतीव्रप्रवेशः पर्वतोपमः। सुदासिक्तसदस्यस्तो रजाराट्दण्डकान्तकः। ऊर्ध्वकेशो जमीडश्च पिप्पलादो बहुश्रवाः। गन्धर्वोऽभ्युदितकेशी वीरपेशो विशारदः। हिरण्यवासा स्तब्धाक्षो ब्रह्मलालितशैशवः। पद्मगर्भो जम्बुमाली सूर्यमण्डलमध्यगः। चन्द्रमण्डलमध्यस्थः खरभागाग्निसंश्रयः। अजीकर्तः शाकलग्र्यः सन्दानः सिंहविक्रमः। प्रभावात्मा जगत्कालकालकालो बृहद्रथः। सारङ्गो यतमान्यश्च सत्कृतिः शुचिमण्डलः। कुमारजित्वनेच्चारी सप्तकन्या मनोरमः। धूमकेतु महाकेतु पक्षिकेतु प्रजापतिः। ऊर्ध्वरेता बलोपायो भूतावर्तसधङ्गमः। रविर्वायुविधाता च सिद्धान्तो निश्चलोचलः। आस्थानकृत् अमेयात्मा अनुकूलश्च दिघो भुवः। ह्रस्वपितामहो नर्तो कालवीर्यो वृकोदरः। सहिष्णुः सह देवश्च सर्वजिच्छत्रुतापनः। पाञ्चरात्रपरोहंसी पञ्चभूतप्रवर्तकः। भूरिश्रवाशिखण्डी च सुयज्ञः सत्यघोषणः। प्रगातप्रणवोहारी प्रमाणप्रणवो निधिः। महोपनिषदो वाक्च वेदनीडक्रीडद्रोत्। भवरोगभिषग्भावो भावसाध्यो भवातिगः। षड्धर्मवर्जितकेशी कार्यवित्कर्मगोचरः। यमविध्वंसनः पाशे यमिवर्गनिषेवितः। मतन् कोमे च कोमेद्यो मेधावी सर्वमेलकः। मनोज्ञदृष्टिमारारी निग्रहः कमलाकरः। नमद्गणेशो गोपीठः सन्तानसन्ततिप्रदः। बहुप्रदो बलाध्यक्षो भिन्नमर्यादभेदनः। अनिर्मुक्तच्चारुदेष्णः सत्याषाढसुराधिपः। आवेदनीयो भेद्यश्च तारणतरुणोरुणः। सर्वलक्षणलक्षण्यो सर्वलोकविलक्षणः। सर्वदक्षसुधाधीशः शरण्यः शान्तविग्रहः। रोहिणीशो वराहश्च व्यक्ताव्यक्तस्वरूपद्रोत्। स्वर्गद्वार सुखद्वार मोक्षद्वार त्रिविष्टपः। अद्वितीय केवलश्च कैवल्यपति अर्हणः। तालपक्षत्तालकरो यन्त्री तन्त्रविभेदनः। षड्रसकुसुमास्त्रश्च सत्यमूलफलोदयः। कलाकाष्ठामुहूर्तश्च मणिबिम्बो जगद्गृणिः। अभयो रुद्रगीतश्च गुणजिद्गुणभेदनः। देवासुरविनिर्माता देवासुरनियामकः। प्रारम्भश्च विरामश्च साम्राज्याधिपतिप्रभुः। पण्डितो गहनारम्भो जीवनो जीवनप्रदः। रक्तदेवो देवमूलो वेदमूलो मनप्रियः। विरोचनः सुधा जातः स्वर्गाध्यक्षो महाकपिः। विराड् रूप प्रजारूपः सर्वदेव शिखामणिः। भगवान् सुमुखस्वर्गो मञ्जुकेशः सुतुन्दिलः। वनमाली गन्धमाली मुक्तमाल्यश्च लोपमः। मुक्तोऽस्तृप्यः सुहृद्भ्राता पिता माता परागतिः। सत्त्वध्वनि सदा बन्धुर्ब्रह्म रुद्रादिदैवतम्। समात्मा सर्वतः सान्त्यः षण्मार्गध्येय सत्पदः। ससङ्कल्पो विकल्पश्च कर्ता स्वादीतपोदनः। विरजो विरजानाथः स्वच्छ शृङ्गो दुरिष्टः। घोणो बन्धुर्महाचेष्टः पुराणपुष्करीक्षणः। अहिर्बुद्ध्यो मुनिविष्णुधर्मयूपतमोहरः। अग्राह्यः शाश्वतः कृष्णप्रवरः पक्षिवाहनः। कपिलः कपतिस्तश्च प्रद्युम्नोमितभोजनः। सङ्कर्षणो महावायुत्रिकालज्ञत्रिविक्रमः। पूर्णप्रज्ञसुधीहृष्टप्रबुद्धः शमनः सदः। ब्रह्माण्डकोटिनिर्माता माधवो मधुसूदनः। षष्पदेकप्रकाशश्च कोटिब्रह्माण्डनायकः। षष्पद्भक्तपराधीनः षष्पदानन्ददायकः। सदानन्द सदावासः सदा सर्वफलप्रदः। ऋतुमान ऋतुपर्णश्च विश्वनेता विभुत्तमः। रुक्माङ्गदप्रियोऽभ्यङ्घो महालिङ्गो महाकपिः। संस्थानस्थानदस्रष्टा जानवीवाहदृक्प्रभुः। माण्डुकेष्टप्रदाता च महाधन्वन्तरिक्षितिः। सभापतिः सिद्धमूलच्चरकादी महापदः। आसन्नमृत्युहन्ता च विश्वास्य प्राणनायकः। बुधो बुधेज्यो धर्मेज्यो वैकुण्ठपति इष्टदः। फलश्रुति इति श्वेतवराहस्य प्रोक्तं हे गिरिकन्यके। समस्तभाग्यदं पुण्यं भूपदिवप्रदायकम्। महापातककोटिघ्नं राजसूयफलप्रदम्। य इदं प्रातरुत्थाय दिव्यं नाम सहस्रकम्। पठते नियते भूत्वा महापापैः प्रमुच्यते। सहस्रनामभिर्दिव्यैः प्रत्यहं तुलसीदलैः। पूजयेद्यो वराहं तु श्रद्धया निष्ठयान्वितः। एवं सहस्रनामभिः पुष्पैवार्तसुगन्धिभिः। अभिजातकुले जातो राजा भवति निश्चयम्। एवं नाम सहस्रेण वराहस्य महात्मनः। न दारिद्र्यम् अवाप्नोति न याति नरकं ध्रुवम्। त्रिकालं एककालं वा पठन्नाम सहस्रकम्। मासमेकं जपेन्मृत्यो भविष्यति जितेन्द्रियः। महतीं श्रियमायुष्यं विद्यां चैवाधिगच्छति। यो वा श्वेतवराहस्य दिव्यै नाम सहस्रकैः। प्रवर्तयेन नित्यपूजां दत्त्वा निर्वाहमुत्तमम्। भवेज्जन्म सहस्रैतु साम्राज्याधिपतिध्रुवम्। रात्रौ श्वेतवराहस्य सन्निधौ य इदं पठेत्। क्षयापस्मारकुष्ठाद्यै महारोगै तथा परैः। मासाद्येव विनिर्मुक्त सजीवेत् शरदां शतम्। सर्वेषु पुण्यकालेषु पठन्नाम सहस्रकम्। सर्वपापविनिर्मुक्त लभते शाश्वतं पदम्। सहस्रनाम पठनाद् वराहस्य महात्मनः। न ग्रहोपद्रवं याति याति शत्रुक्षयं तथा। राजा च दासतां याति सर्वे यान्ति च मित्रताम्। श्रियच्च स्थिरतां यान्ति यान्ति सर्वेऽपि सौहृदम्। राजदस्युग्रहादिभ्यो भ्याद्यादिभ्यश्च किञ्चन न भयं जायते क्वापि वृद्धि तस्य दिने दिने। विप्रतु विद्याम् आप्नोति क्षत्रियो विजयी भवेत्। वार्दुष्य विभवं याति वैश्यशूद्रसुखं व्रजेत्। सकामखाम आप्नोति निष्कामो मोक्षमाप्नुयात्। महाराक्षसभेतालभूतप्रेतपिशाचकाः रोगा सर्पविषाद्याश्च नश्यन्त्यस्य प्रभावतः। य इदं शृणुयान्नित्यं यश्चापि परिकीर्तयेत्। नामङ्गलमवाप्नोति सोमुद्रेह च मानवः। नमः श्वेतवराहाय नमस्ते परमात्मने। लक्ष्मीनाथाय नाथाय श्रीमुष्णब्रह्मणे नमः। यः पठेत् शृणुयान्नित्यम् इमं मन्त्रं नघात्मजे स पापपाशनिर्मुक्त प्रयाति परमां गतिम्। इति श्रीस्कन्दपुराणे श्री उमामहेश्वर संवादे श्रीवराहसहस्रनाम स्तोत्रम् सम्पूर्णम्। हरिः ओम् तत्सत्।